नमः परमर्षिभ्यो नमः परमर्षिभ्यः। अथ कृष्णयजुर्वेदीय कठोपनिषत् प्रथमोऽध्यायः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ उषन्नवै वाजस्रवसः सर्ववेदसन्दधौ तस्य नचिकेता नामां पुत्रासां तं ह कुमारं सन्दं दक्षिणासु नीयमानासु श्रद्धा विवेशः सोमन्यदां पीदोदगा जद्दत्रिणाः दुग्धदोहा निरिन्द्रियाः अनन्दानामदे लोकाः तां स गच्छति ताददद सहोवाच पितरं तदा कस्मै मां दास्यसीति द्वितीयं तृतीयं तहुं होवाच मृत्यवे त्वा ददामि इति। बहूनामीमि प्रथमः बहूनामीमि मध्यमः किं सुद्गमस्य कर्तव्यं यन्मयाद्य करिष्यति। अनुपश्य यथा पूर्वे प्रतिपश्य तथा परे सस्यमिव मर्त्यः पच्यते सस्यमिवाजायते पुनः। वैश्वानरः प्रविशति अतिथिर्ब्राह्मणो गृहान् तस्यैतां शान्तिं कुर्वन्ति हरवैवश्यदोदगम्। आशा प्रतीक्षे सङ्गतं सूनृतां च इष्टापूर्तं पुत्रपशूं च सर्वान् एतद्वृन्दे पुरुषस्याल्पमेधसः यस्याननश्नन् वसति ब्राह्मणो गृहे। तिस्रो रात्रिर्यदवास्यर्गृहे मे अनश्नन् ब्रह्मन् अदितिर्नमस्यः। नमस्तेस्तु ब्रह्मन् स्वस्ति मे अस्तु तस्मात् प्रति त्रीन् वरान् वृणीक्ष्वः। शान्तः सङ्कल्प सुमनाय दास्यात् वीदमन्योर्गौतमो माभिमृत्यों त्वं प्रसृष्टं माभिवदेत् प्रतीतः। एतत्त्रयाणां प्रथमं वरं वृणे यथा पुरस्तात् भविता प्रतीतः औदालकीरारुणिमत्प्रसृष्टः। सुखं रात्रि शयिता वीदमन्युः त्वां दृदवान् मृत्युमुहात् प्रमुक्तम्। स्वर्गे लोके न भयं किञ्चनास्ति न तत्र त्वं न जरयाभिवेभिम्। उभे तीर्त्वा शनाया पिपासे शोकादिगो मोदते स्वर्गलोके। सत्त्वमग्निं स्वर्गमत्येषि मृत्यो ब्रब्रूहितं श्रद्धदानाय मह्यं। स्वर्गलोकामृतत्वं भजन्ते एतद्विधीयेन वृणे वरेण। प्रतिब्रवीमि तगुमे निबोध स्वर्गमग्निं नचिकेता
आनन्दलोकाप्तिमधो प्रदिष्टा विद्धि त्वमेदं निहितं गुहायां लोकादिमग्निं तमुवाच तस्मै या इष्टका यावतिर्वा यदा वा स चापि तत्प्रत्यवदोक्तमद्य अदास्य मृत्युं पुनरेवाह तुष्टः तमब्रवीदि प्रियमाणो महात्मा वरं तवेहाद्य ददामि भूयः तवैव नाम्ना भविदायमग्निः शृङ्गाञ्जेमा अनेकरूपां गृहाणाम् त्रिनाचिकेत त्रिभिरेत्य सन्धिं त्रिकर्मकृत्तरति जन्म मृत्युः ब्रह्मजज्ञं देहमीट्यं विदित्वा निजायेमां शान्तिमत्यन्तमेदीं त्रिनाचिकेतत्रयमेतद्विदित्वा य एवं विद्वान् चिनुते नाचिकेतं स मृत्युपाशान् पुरतः प्रणोद्य शोकादिको मोदते स्वर्गलोके एष ते अग्निर्नचिकेतः स्वर्ग्यः यमवृणीता द्वितीयेन वरेण एदमग्निं तवैव प्रविक्षन्ति जनासः तृतीयं वरं नचिकेतो वृणीक्ष्वाम् इयं प्रेते विचिकित्सा मनुष्ये अस्ति तेगे नायमस्तीति चैगे एतद्विद्वान् अनुशिष्टत्वयाहं वराणामेष वरस्तृतीयः देवैरत्रापि विचिकित्सितं पुरा न हि सुविज्ञेयमनुरेष धर्मः अन्यं वरं नचिकेतो वृणीक्ष्व मामोपरोत्सीरधीमासृजैनम् देवैरत्रापि विचिकित्सितं किल त्वं च मृत्यो यन्न सुविज्ञेयमाद्धां वक्ता चास्य त्वाग्धन्यो न लभ्यः नान्यो वरस्तुल्य एतस्य कच्चित् शतायुषः पुत्रपौत्रान् वृणीक्ष्व बहून् पशून् हस्तिहिरण्यमश्वान् भूमेर्महदायतनं वृणीक्ष्व स्वयं जजीव शरदो यावदिच्छसि एतत्तुल्यं यदि मन्यसे वरं वृणीक्ष्ववित्वं चिरजीविकां च महाभूमौ नचिकेतस्त्वमेदि कामानां त्वा कामभाजं करोमि कामा दुर्लभामर्त्यलोके सर्वान् कामच्छन्दः प्रार्थयस्व इमा रामा शरदा सदूर्याः न हीदृशा लम्भनीया मनुष्यैः आभिर्मत्प्रत्याभिपरिचारयस्व नचिकेतो मरणं मानुप्रक्षिः शोभावामर्त्यस्य यथन्दकैतद् सर्वेन्द्रियाणां जरयन्ति तेजः अभि सर्वं जीवितमल्पमेव तवैव वाह तव नृत्यगीते न वित्तेन तर्पणीयो मनुष्याः लप्स्यामहे वित्तमद्राक्षचेत्त्वां जीविष्यामो यावदिष्यस्वयि त्वं वर
विचिकित्सन्ति मृत्यो यस्साम्बराये महदि ब्रूहि नस्तद् यो यो वरो गूढमनुप्रविष्टः नान्यं तस्मान् नचिकेता वृणीते। इति प्रथमवल्ली समाप्तम्। अथ द्वितीयवल्लिः। अन्यश्रेयो अन्यदुदैव प्रेयः ते युभे नानार्थे पुरुषं सिनीदः तयो श्रेय आधदानस्य साधु भवति हीयते अर्थाद्यौ प्रेयो वृणीते। श्रेयश्च प्रेयश्च मनुष्यमेधः तौ संवरित्या विविनक्ति धीरः श्रेयो हि धीरो हि अभिप्रेयसो वृणीते प्रेयो मन्दो योगक्षेमाद् वृणीते। सत्त्वं प्रियान् प्रियरूपां च कामान् अभिध्यायन् नचिकेतोऽत्यस्राक्षिः नैदां शृङ्गा वित्तमैव वाप्सः यस्यां मज्जन्ति बहवो मनुष्याः। धूरमेते विपरीते विशूचि अविद्याया च वित्ते विज्ञाधा विद्या वीप्सितं नचिकेतसं मन्ये नत्वा कामा बहवो लोलुपन्था। अविद्यायामन्दरे वर्तमानाः स्वयं धीरा पण्डितं मन्यमानाः दण्ड्रम्यमाणां पर्यन्ति मूढाः अन्तेनैव नीयमानाय दान्ताः। न साम्बराय प्रतिभाति बालं प्रमाद्यन्तं वित्तमोहेन मूढम् अयं लोको नास्ति परैति मानि पुनः पुनर्वशमापत्यते मे। श्रवणायामपि बहुभिर्यो न लभ्यः शृण्वन्तोऽपि बहवो यन्न विद्युः। आश्चर्यो वक्ता कुशलोऽस्य लब्ध्वः आश्चर्यो ज्ञाता कुशलानुशिष्टः। न नरेण वरेण प्रोक्त एषः सुविज्ञेयो बहुधा चिन्त्यमानः अनन्यप्रोक्ते गतिरिति नास्ति अनीयान्धुर्दर्कमणुप्रमाणात्। नैषा तर्केण मदिराभयेन प्रोक्तानानेनैव सुविज्ञाय प्रेष्टाम् यत् यां त्वमापस्सादृधृतिर्बदासि त्वां तृण्णो भूयान्नचिकेत पृष्टा। जानाम्यहं शेवधिर्यत्यनित्यं न ह्याध्रुवे प्राप्यते हि ध्रुवं तद् तदो मया नाचिकेतच्चिदोऽग्निः अनित्यैर्द्रव्ये प्राप्तवानस्मि नित्यम्। कामान्यस्याप्तिं जगतः प्रतिष्ठां क्रतोरनन्द्यमभयस्य पारं स्तोमं महदुरुगायं प्रतिष्ठां दृष्ट्वा धृत्या धीरो नचिकेतोऽत्यस्राक्षिः। तं दूर्दर्शं गूढमनुप्रविष्टं गुहागिदं गौवरेष्टं पुराणम् अध्यात्मयोगादिगमेन देवं मत्वा धीरो हर्षशोकौ जहाति। एतत् श्रुत्वा संपरिगृह्यमर्त्यः प्रवृह्य धर्ममनुपेदमाप्यां समोदते मोदनीयं हि लब्ध्वा विवृतं सल्मा नचिकेतसं मन्ये।
अन्यत्र धर्माद् अन्यत्राधर्मान् अन्यत्रास्मात् कृताकृताद् अन्यत्र भूताच्च भव्याच्च यत्तत् पश्यसि तद्वद। सर्वे वेदा यत्पदमापनन्ति तपांसि सर्वाणि च यद्वदन्ति यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण ब्रवीमि। ओमित्येतत् एतत् एवाक्षरं ब्रह्म एतत् एवाक्षरं परम् एतत् एवाक्षरं ज्ञात्वा यो यदिच्छसि तस्य तत्। एतदालम्बनं श्रेष्ठ एतदालम्बनं परम् एतदालम्बनं ज्ञात्वा ब्रह्मलोके महीयते। न जायते म्रियते वा विभज्यते नायं कुतश्चिन्न बभूव कच्चित्। अजो नित्यशाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे। हन्ता चेन्मन्यते हन्तुं हतश्चेन्मन्यते हतम् उभौ तौ न विजानीतः नायं हन्ति न हन्यते। अणोरणीयान् महतो महीयान् आत्मास्य जन्तोर्निहितो गुहायां तमक्रतुः पश्यति वीरशोकः धातुप्रसादान् महिमानमात्मनः। आसीनो दूरं व्रजति शयानो याति सर्वतः कस्त्वं मदामदं देवं मदन्यो ज्ञातुमर्हति। अशरीरं शरीरेषु अनवस्थेषु अवस्थितं महान्तं विभुमात्मानं मत्वा धीरो न शोचति। नायमात्मा प्रवचनेन लभ्यः न मेधया न बहुना शृणेन यमेवैष वृणुते तेन लभ्यः तस्यैषात्मा विवृणुते तनुस्याम्। नाविरतो दुश्चरितात् नाशान्तो न समाहितः नाशान्तमानसो वापि प्रज्ञानेनैव वाप्नुयाम्। यस्य ब्रह्मजक्षत्रं च उभे भवदोदनः मृत्योस्य उपसेचनं क इद्धा वेद यत्र सः। इति द्वितीयवल्ली समाप्तम्। अथ तृतीयवल्लिः। हृदं पिबन्तो सुहृदस्य लोके गुहां प्रविष्टो परमे परार्थे छायातपो ब्रह्मविदो वदन्ति। पचायज्ञे ये च तृणाचिकेताः यस्येतुरीजानानाम् अक्षरं ब्रह्म यत्परम् अभयं तितीर्षदां पारं नाचिकेतं शकेमहि। आत्मानं रथिनं विद्धि शरीरं रथमेव धु बुद्धिं दुसारथिं विद्धि मनः प्रग्रहमेव च। इन्द्रियाणि हयानाहुः विषयान् तेषु गोचरान् आत्मेन्द्रियमनोयुक्तं भोक्तेर्धाहुर्मनीषिणः। यस्तु विज्ञानवान् भवति अयुक्तेन मनसा सदा तस्येन्द्रियाणि वश्यानि दुष्ट्वा इव शारदेः। यस्तु विज्ञानवान् भवति युक्तेन मनसा सदा तस्येन्द्रियाणि वश्यानि सदश्वा इव शारदेः।
संसारं चाधिगच्छति यस्तु विज्ञानवान् भवति समनस्कः सदा शुचिः सदु तत्पदमाप्नोति यस्तु भूयो न जायते विज्ञानसाधधिर्यस्तु मनः प्रग्रहवान् नरः सोऽध्वनः परमाप्नोति तद्विष्णो परमं पदम् इन्द्रियेभ्यः परा ह्यर्थाः अर्थेभ्यश्च परं मनः मनसस्तु परा बुद्धिः बुद्धेरात्मा महान् परः महदः परमव्यक्तम् अव्यक्तादु पुरुषः परः पुरुषान्न परं किञ्चित् सा काष्ठा सा परा गतिः एष सर्वेषु भूतेषु गूढोल्मानः प्रकाश्यते दृश्यते त्वग्रया बुद्ध्या सूक्ष्मया सूक्ष्मदर्शिभिः यस्त्वेवां मनसि प्राज्ञः तदश्वे ज्ञानात्मनि ज्ञानात्मनि महदि नियत्से तदश्वे शान्तात्मनि उत्तिष्ठदा जाग्रदा प्राप्य वरान् निबोधदाम् शूरस्य दारा निशिदा दुरत्यया दुर्गं वदस्तत् कवयो वदन्ति अशब्दमस्पर्शमरूपमव्ययं तथा रसं नित्यमगन्धवच्चयत् अनाद्यन्तं महदः परं ध्रुवं निजायतन्मृत्यु मुखात् प्रमुच्यते नाचिकेदमुभाख्यानं मृत्योर्प्रोक्तं सनातनम् उक्त्वा श्रुत्वा च मेधावी ब्रह्मलोके महीयते य इमं परमं गुह्यं श्रावयेत् ब्रह्म संस्थिति प्रयतश्राद्धकाले वा तथानन्द्याय कल्पते तथानन्द्याय कल्पद इति। ओम शान्ति शान्ति शान्तिः इति तृतीयवल्ली समाप्तम् इति प्रथमोऽध्यायः समाप्तः। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शान्ति शान्ति शान्तिः। ओम नमः परमर्षिभ्यो नमः परमर्षिभ्यो नमः परमर्षिभ्यः। हरिः ओम तत्सत्।